नमस्कार प्यारे भक्तों, सिर्फ 5 सेकंड में उसकी ही ज़िंदगी बदल गई। प्यारे भक्तों, एक शिव भक्त की सिर्फ 5 सेकंड में उसकी ज़िंदगी बदल गई। सिर्फ 7 करोड़ रुपए अचानक कहाँ से आए, कैसे आए थे, कोई नहीं जानता था, लेकिन वो जानता था सिर्फ एक मंत्र से। वह शिव का रहस्यमय मंत्र, चमत्कारिक मंत्र, जिसे सदियों से छुपा कर रखा गया था, सिर्फ एक साधकों के लिए। वही मंत्र जो ध्यान, ऊर्जा और धन को एक साथ खींच लगता है, जिसे सुनते ही आपकी चेतना बदलने लगती है और ब्रह्मांड आपके लिए रास्ते खोलने लगता है। क्या यह मय संयोग था या भगवान शिव की कृपा थी? क्या आप भी तैयार हैं आपके जीवन के सबसे बड़े परिवर्तन के लिए? तो इसे ध्यान से सुनिए और पूरे मन और विश्वास के साथ सुनिए, क्योंकि यह सिर्फ एक मंत्र नहीं है, बल्कि ये ब्रह्मांडीय कोड है जिससे आपसे सीधा जुड़ा जाता है। तो प्यारे भक्तों, आंख बंद कीजिए और अपने भीतर उस ऊर्जा को महसूस कीजिए जो आपके भाग्य का नक्शा पलट सकती है। तो प्यारे भक्तों, तैयार हो जाइए, भगवान शिव ने स्वयं आपको सुना है। तो शुरू करते हैं उस शिव चमत्कारिक मंत्र को। मंत्र इस प्रकार है। ओम शिवाय धन्दाय नमः। हर हर महादेव लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदाकाय श्रीं ह्रीं क्लीं नमः। शिवाय संकल्प सिद्धि इच्छापूर्ति। ओम कुबेर शिव समाय। ओम शिवाय दंडाय नमः। हर हर महादेव लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः। शिवाय संकल्प इच्छिद्धि इच्छापूर्ति। ओम कुबेर शिव समाय। ओम शिवाय दंडाय नमः। हर हर महादेव लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः। शिवाय संकल्प सिद्धि इच्छापूर्ति। ओम कुबेर शिव समाय। ओम शिवाय दंडाय नमः। हर हर महादेव लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः। शिवाय संकल्प सिद्धि इच्छापूर्ति। ओम कुबेर शिव समाय। ओम शिवाय दंडाय नमः। हर हर महादेव लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः। शिवाय संकल्प सिद्धि इच्छापूर्ति। ओम कुबेर शिव समाय। ओम शिवाय दंडाय नमः। हर हर महादेव लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिप्रदायकः श्रीं ह्रीं क्लीं नमः। शिवाय संकल्प सिद्धि इच्छापूर्ति। ओम कुबेर शिव समाय। ओम शिवाय दंडाय नमः। हर हर महादेव लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदाकाय श्रीं ह्रीं क्लीं नमः। शिवाय संकल्प सिद्धि इच्छापूर्ति। ओम कुबेर शिव समाय। ओम शिवाय दंडाय नमः। हर हर महादेव लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः। शिवाय संकल्प इच्छिद्धि इच्छापूर्ति। ओम कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिप्रदायकः श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प इच्छिति इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिप्रदायकः श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दन्दाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय। श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प इच्छिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिप्रदायकः श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प इच्छिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिप्रदायकः श्रीं ह्रीं क्लीं नमः शिवाय। संकल्पसिद्धि इच्छापूर्ति ॐ कुबेर शिव समाय। ॐ शिवाय दण्डाय नमः। हर हर महादेव लक्ष्मीप्रदेव। ॐ त्र्यम्बकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प सिद्धि इच्छा पूर्ति। ओम कुबेर शिव समायः। ओम शिवाय दंडाय नमः। हर हर महादेव। लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प इच्छिति इच्छा पूर्ति। ओम कुबेर शिव समायः। ओम शिवाय दंडाय नमः। हर हर महादेव। लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प सिद्धि इच्छा पूर्ति। ओम कुबेर शिव समायः। ओम शिवाय दंडाय नमः। हर हर महादेव। लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प सिद्धि इच्छा पूर्ति। ओम कुबेर शिव समायः। ओम शिवाय दंडाय नमः। हर हर महादेव। लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प सिद्धि इच्छा पूर्ति। ओम कुबेर शिव समायः। ओम शिवाय दंडाय नमः। हर हर महादेव। लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिप्रदायकः श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प सिद्धि इच्छा पूर्ति। ओम कुबेर शिव समायः। ओम शिवाय दंडाय नमः। हर हर महादेव। लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प सिद्धि इच्छा पूर्ति। ओम कुबेर शिव समायः। ओम शिवाय दंडाय नमः। हर हर महादेव। लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प इच्छिति इच्छा पूर्ति। ओम कुबेर शिव समायः। ओम शिवाय दंडाय नमः। हर हर महादेव। लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदायकाय श्रीं ह्रीं क्लीं नमः शिवाय। संकल्प सिद्धि इच्छा पूर्ति। ओम कुबेर शिव समायः। ओम शिवाय दंडाय नमः। हर हर महादेव। लक्ष्मी प्रदेव। ओम त्र्यंबकं शक्तिदाय।